नमस्ते प्रियमित्राणि, विभक्तिपरिचयस्य द्वितीयभागं प्रति सर्वेषां स्वागतम्। नमस्ते, वेल्कम् टु विभक्तिपरिचय सेकेण्ड् पार्ट्। प्रथमभागे वयं प्रथमा द्वितीया तृतीया विभक्तीः अधिकृत्य चर्चां कृतवन्तः। इन् फस्ट् पार्ट् वी डिस्कस्ड् अबौट् फस्ट्, सेकेण्ड् अण्ड् तर्ड् केस्। आम्, तत्र केचन प्रश्नाः आसन् खलु, तस्य उत्तराणि आदौ वदामि। सर्वेभ्यः उत्तराणि प्राप्तानि खलु। इदानीं वयं चतुर्थी, पञ्चमी, षष्ठी, सप्तमी विभक्तीः अधिकृत्य चर्चां कुर्मः। इन् दिस् पार्ट् वी आर् डिस्कसिङ्ग् अबौट् फोर्त्, फिफ्त्, सिक्स्त् अण्ड् सेवेन्त् केस्। तत्र आदौ चतुर्थी विभक्ति। चतुर्थी विभक्तिरूपाणि कथं भवति? बालकाय, बालकाभ्यां, बालकेभ्यः इति भवति। स्त्रीलिङ्गे बालिकाशब्दस्य कथं भवति? बालिकायै, बालिकाभ्यां, बालिकाभ्यः इति भवति। नपुंसकलिङ्गेपि पुल्लिङ्गवद् मित्रशब्दं पश्यामः। मित्राय, मित्राभ्यां, मित्रेभ्यः एवं भवन्ति रूपाणि। अस्य प्रयोगः कथं भवति? हौ इस् इट् यूसेज्? वी जस्ट् लुक् देट्। अत्र आदौ पुल्लिङ्गस्य बालकशब्दस्य पश्यामः। माता बालकाय भोजनं ददाति। मदर् गिव्स् फुड् फोर् हर् सन्। एतत् एकवचने अस्ति। द्विवचने, बहुवचने च कथं भवन्ति वाक्यानि? भवन्तः स्वयम् अभ्यासं कुर्वन्तु। हियर् वी यूस्ड् सिङ्गुलर् फार्म् आफ् बालकशब्द. हौ इट् विल् कम् इन् ड्युवल् एण्ड् प्लूरल्? यु केन् डू इट् युवर् सेल्फ्. स्त्रीलिङ्गे बालिकाशब्दस्य चतुर्थी विभक्तिं पश्यामः। माता बालिकायै भोजनं ददाति। मदर् गिव्स् फुड् फोर् हर् डाटर्. द्विवचने, बहुवचने च रूपाणि कथं भवन्ति इति स्वयमेव चिन्तयन्तु, लिखन्तु. यु केन् ट्रै टु रैट् हौ इट् विल् कम् इन् ड्युवल् एण्ड् प्लूरल्. नपुंसकलिङ्गेपि चतुर्थीविभक्तिरूपाणि भवन्त्येव. मित्रशब्दं पश्यामः। माता मित्राय पुस्तकं ददाति. मदर् गिव्स् बुक् फोर् ए फ्रेण्ड्. अत्रापि द्विवचनं, बहुवचनं च भवन्तः स्वयं चिन्तयन्तु. दिस् सेण्टेन्स् इन् सिङ्गुलर् फार्म्. यु केन् रैट् ड्युवल् एण्ड् प्लूरल् फार्म् आफ् दीस् युवर् सेल्फ्. प्रियमित्राणि, किमर्थम् इति प्रश्नस्य उत्तरमपि चतुर्थी विभक्ति उपयुज्य दातुं शक्नुमः. डियर् फ्रेण्ड्स्, वी आर् यूसिङ्ग् चतुर्थी विभक्ति टु इण्डिकेट् द पर्पस् आल्सो. फार् एक्साम्पल्, बालकः विद्यालयं गच्छति. ए बाय् गोयिङ्ग् टु स्कूल्. बालकः किमर्थं विद्यालयं गच्छति? द बाय् गोयिङ्ग् टु स्कूल् फोर् वाट्? तस्य उत्तरं भवति बालकः पठनाय विद्यालयं गच्छति. द बाय् गोयिङ्ग् टु स्कूल् फोर् स्टडीङ्ग्. इदानीम् अन्यानि उदाहरणानि अपि पश्यन्तु. बालकः क्रीडनाय क्रीडाङ्गणं गच्छति. द बाय् गोयिङ्ग् टु प्ले ग्रौण्ड् फोर् प्लेयिङ्ग्. एवम् अन्यानि उदाहरणानि अपि भवन्तः चिन्तयन्तु. अग्रिमा अस्ति पञ्चमी विभक्ति. फ्रम् इति अर्थे उपयुज्यते. बालकशब्दस्य पुल्लिङ्गस्य पञ्चमी विभक्तिरूपाणि कथं भवन्ति? बालकात्, बालकाभ्यां, बालकेभ्यः इति. स्त्रीलिङ्गे कथं भवति? बालिकायाः, बालिकाभ्यां, बालिकाभ्यः इति भवन्ति. नपुंसकलिङ्गस्य मित्रशब्दस्य अपि पुल्लिङ्गशब्दवद् मित्रात्, मित्राभ्यां, मित्रेभ्यः इति भवन्ति. अस्य प्रयोगः कथं भवति?
How it will use? We can just discuss that. उदाहरणार्थं वृक्षशब्दं स्वीकुर्मः पुल्लिङ्गे. बालकशब्दवत् वृक्षात्, वृक्षाभ्यां, वृक्षेभ्यः इति भवन्ति रूपाणि. We are using vriksha shabdaha. Vriksha means tree. It will come like bala shabdaha. Vrikshat parnam patati iti udaharanam. This is the example. One leaf is falling down from a tree. एतद् वाक्यम् एकवचने अस्ति. द्विवचनं बहुवचनं च स्वयं रचयन्तु. This sentence is in singular form. You can write it द्विवचनं and बहुवचनं, dual and plural. स्त्रीलिङ्गे लता शब्दं स्वीकुर्मः. क्रीपर् इति अर्थः. लतायाः, लताभ्यां, लताभ्यः इति रूपं भवति. फ्रम् द क्रीपर् इत्यर्थः. लतायाः पुष्पं पतति. ए फ्लवर् फालिङ्ग् डौन् फ्रम् ए क्रीपर्. नपुंसकलिङ्गार्थं पात्रम् इति शब्दं स्वीकुर्मः. पात्रं नाम वेसल. पात्रात्, पात्राभ्यां, पात्रेभ्यः इति रूपाणि. पात्रात् अहं भोजनं स्वीकरोमि. I am taking some food from the vessel. Dear friends, these sentences also in singular form. You have to write it dual and plural form. Agrima asti षष्ठी विभक्तिः. Next is sixth case. Generally, the sixth case using to get the meaning of. बालकशब्दस्य षष्ठी विभक्तिरूपाणि कथं भवन्ति? बालकस्य, बालकयोः, बालकानां. स्त्रीलिङ्गे बालिकाशब्दस्य बालिकायाः, बालिकयोः, बालिकानाम् इति भवति. नपुंसकलिङ्गे पुल्लिङ्गवत् मित्रस्य, मित्रयोः, मित्राणाम्. These are the sixth case forms. प्रयोगान् पश्यामः. बालकस्य इति. बालकस्य नाम रमेशः. Ramesha is the name of that boy. बालकस्य हस्ते पुष्पाणि सन्ति. Flowers are there in hands of one boy. बालकस्य इति एकवचने अस्ति. बालकयोः, बालकानाम् इति द्विवचने, बहुवचनेपि वाक्यानि रचयन्तु. बालकस्य is in singular form. You can write it dual and plural form. स्त्रीलिङ्गे बालिका शब्दं स्वीकुर्मः. बालिकायाः नाम ललिता. बालिकायाः हस्ते पुष्पाणि सन्ति. नपुंसकलिङ्गे पश्यामः. मित्रं. मित्रस्य नाम मधु. मित्रस्य हस्ते पुस्तकानि सन्ति. These are also in singular form. Don't forget to write it dual and plural form. Agrima asti saptami vibhakti. Next one is seventh case. It means on, in, at. अत्र रूपाणि कथं भवन्ति? पुल्लिङ्गे बालकशब्दस्य बालके, बालकयोः, बालकेषु. स्त्रीलिङ्गे बालिकायां, बालिकयोः, बालिकासु. नपुंसकलिङ्गे मित्रशब्दस्य मित्रे, मित्रयोः, मित्रेषु. These are the seventh case form. प्रयोगान् पश्यामः. पुल्लिङ्गे वृक्षशब्दमेव स्वीकुर्मः. We are using the word vriksha to understand its usage. Vrikshe phalani santi. There have many fruits on the tree. स्त्रीलिङ्गे पेटिका शब्दं स्वीकुर्मः. पेटिका means box. पेटिकायां वस्त्राणि सन्ति. Dresses are in the box. नपुंसकलिङ्गस्य पठनार्थं पात्रम् इति शब्दमेव स्वीकुर्मः. पात्रे लड्डुकानि सन्ति. Sweets are in the vessel.
एतानि वाक्यानि अपि एकवचनानि सन्ति। एतेषामपि द्विवचन-बहुवचनरूपाणि निश्चयेन लेख्यानि. These are the sentences also in singular form. You should write it dual and plural form. If you have any doubt, you should discuss with your teacher. प्रियमित्राणि, अस्मिन् वर्गे वयं चतुर्थी, पञ्चमी, षष्ठी, सप्तमी विभक्तिः अधिकृत्य चर्चां कृतवन्तः. We discussed in this video about Chaturthi, Panchami, Shashti and Saptami, 4th, 5th, 6th and 7th cases. You can watch this video again and again. Do the tasks. If you have any doubts, you should discuss with your teacher. Dhanyavadaha. Thank you.